तस्य महिमा पादस्य विश्वाभूतानि पादोद्बुधैर्पुरुषः ततो विश्वं जग्रामदो तस्मात् विराड जायतः जातो अत्यरिच्यतः यत्पुरुषेण हविषा वसन्तो हस्यासीदाद्यम् सप्तास्यासन् परिधयः देवायज्ञग्रन्थम् भाना यज्ञम् परिषेत्रोक्षन्नाजातमग्रता देवायजन्ता अस्माद्यज्ञात् सर्वहुतः चक्रे वायुज्ञानो अस्माद्यज्ञात् सर्वहुतः भवाजस्य संगधे धीरेण स्नापयामि आमोहिष्यामि भुवस्तानमोर्जेत धातना महेरणाय लिप्यते योगश्रुतमानसस्य वायुव्यानः अनन्तमाङ्गोयस्क्षयाय निर्मला आपो जनयथा जनाः दधिप्रावन्नाकार्यं विष्णारस्वस्य वाजिनः आयोगं हितारिषतो स्नापयामि आविष्णां शुक्रमदिद्योतलतेजोषदेवो वस्तुतोत्मनात्मचित्रेण पवित्रेण सूर्यस्य रश्मिभिः अस्तु सूर्यः करुणाय वायवे बृहस्पतये मधुमाङ्गलाभ्यः स्नानमहं करिष्ये अप्सरसुजो गन्धो गन्धर्वेषु जयक्षिरः दैवो यो मानुषो गन्धः समानगन्धस्वरभिर्जुषता गन्धोदकेन स्नापयामि तदश्रुतौ योपाम् पुष्पम् भेदा पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावापाम् पुष्पो पुष्पवान् प्रजावान् पशुमान् भवति